उत्तिष्ठन्त भूतविजाताः इति भूतमार्गाः च ब्रह्मकर्म समार्भेत् प्राणायाम्या नागराज यज्ञोपवीताय नमः स्थूलकण्ठाय नमः गणाध्यक्षाय नमः येरम्बाय नमः स्कन्धपूर्वजाय नमः अन्त्योन्मुक्ताय नमः अर्धार्धात्रे नमः विश्वतीर्थागहरिणे नमः प्रेमगुप्रेभक्ताय नमः श्वेतकुलपराय नमः धर्मेन्द्रप्रहर्तने नमः उपस्यापदेन शङ्कराध्यापमुक्ताय नमः लक्ष्मीकृतमस्तने नमः दशलक्ष्मीकामोदारग्नानिवासाय नमः श्रीवत्सवाय नमः वनमालाय नमः योगमायायै नमः वैष्णव्यै नमः विमलाय नमः सृष्ट्यै नमः उत्कर्षण्यै नमः प्रज्ञायै नमः सत्यायै नमः ऐशान्यै नमः अनुकम्पाय नमः पितामह्यै नमः व्याप्त्यै नमः कान्ताय नमः तृप्ताय नमः श्रद्धाय नमः विद्याय नमः जयाय अक्षरवर्गं पట్టుకోండి గణపతికి నమస్కారం చేసుకోండి महागणपति ध्यानं कुर्यात् स्वाघनानां गणपतिं हवामहे कविं कवीनामुमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानं शृण्वन्नोतिविश्चितसादनं महागणाधिपतये नमः शुक्लाम्बरधरं विष्णुं चन्द्रविधं प्रसन्नावदनं ध्याये सर्वविघ्नोपशान्तये यश्यद्गरदावत्राध्यादानि सद्यापरिषदं विघ्नं निघ्नं च सदनं स्वक्षे नन्दमाश्रये तदेव लग्नं तदेव ताराबलं चन्द्रबलं तदेवाद्यावलं देवलं तदेव लक्ष्मीप्रेतेन्द्रेण स्वरामि यत्र योगेश्वर कृष्णचरणार्धधनुर्धरः तत्र श्रीजयार्भूते द्वारे चन्द्रमा स्मृते सकलकल्याणभाजनमुद्राय देव स्वयमुद्यं प्रजां शरणं हरिं सर्वदा सर्वकार्येषु दासतेषां मङ्गलम् तेषां कृतिष्ठ भगवान् मङ्गलाय समानेः लाभस्तेषां देयस्तेषां कृतस्तेषां तराभुवः येषां देवरस्याम हृदयस्थो जनार्दनाभ्यो नमः అక్షరవర్గం పట్టుకోండి గణపతికి నమస్కారం చేసుకోండి महागणपति ध्यानं कुर्यात् स्वाघनानां गणपतिं हवामहे कविं कवीनामुमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानं शृण्वन्नोतिविश्चितसादनं महागणाधिपतये नमः शुक्लाम्बरधरं विष्णुं चन्द्रविधं प्रसन्नावदनं ध्याये सर्वविघ्नोपशान्तये यश्यद्गरदावत्राध्यादानि सद्यापरिषदं विघ्नं निघ्नं च सदनं स्वक्षे नन्दमाश्रये तदेव लग्नं तदेव ताराबलं चन्द्रबलं तदेवाद्यावलं देवलं तदेव लक्ष्मीप्रेतेन्द्रेण स्वरामि यत्र योगेश्वर कृष्णचरणार्धधनुर्धरः तत्र श्रीजयार्भूते द्वारे चन्द्रमा स्मृते सकलकल्याणभाजनमुद्राय देव स्वयमुद्यं प्रजां शरणं हरिं सर्वदा सर्वकार्येषु दासतेषां मङ्गलम् तेषां प्रतिष्ठ भगवान् मङ्गलाय समानेः लाभस्तेषां देयस्तेषां कृतस्तेषां तराभुवः येषां देवरस्याम हृदयस्थो नमः అక్షరవర్గం పట్టుకోండి గణపతికి నమస్కారం చేసుకోండి महागणपति ध्यानं कुर्यात् स्वाघनानां गणपतिं हवामहे कविं कवीनामुमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानं शृण्वन्नोतिविश्चितसादनं महागणाधिपतये नमः शुक्लाम्बरधरं विष्णुं चन्द्रविधं प्रसन्नावदनं ध्याये सर्वविघ्नोपशान्तये यश्यद्गरदावत्राध्यादानि सद्यापरिषदं विघ्नं निघ्नं च सदनं स्वक्षे नन्दमाश्रये तदेव लग्नं तदेव ताराबलं चन्द्रबलं तदेवाद्यावलं देवलं तदेव लक्ष्मीप्रेतेन्द्रेण स्वरामि यत्र योगेश्वर कृष्णचरणार्धधनुर्धरः तत्र श्रीजयार्भूते द्वारे चन्द्रमा स्मृते सकलकल्याणभाजनमुद्राय देव स्वयमुद्यं प्रजां शरणं हरिं सर्वदा सर्वकार्येषु दासतेषां मङ्गलम् तेषां प्रतिष्ठ भगवान् मङ्गलाय समानेः लाभस्तेषां देयस्तेषां कृतस्तेषां तराभुवः येषां देवरस्याम हृदयस्थो जनार्दनापदां भर्ताभ्यो नमः అక్షరవర్గం పట్టుకోండి గణపతికి నమస్కారం చేసుకోండి महागणपति ध्यानं कुर्यात् स्वाघनानां गणपतिं हवामहे कविं कवीनामुमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानं शृण्वन्नोतिविश्चितसादनं महागणाधिपतये नमः शुक्लाम्बरधरं विष्णुं चन्द्रविधं प्रसन्नावदनं ध्याये सर्वविघ्नोपशान्तये यश्यद्गरदावत्राध्यादानि सद्यापरिषदं विघ्नं निघ्नं च सदनं स्वक्षे नन्दमाश्रये तदेव लग्नं तदेव ताराबलं चन्द्रबलं तदेवाद्यावलं देवलं तदेव लक्ष्मीप्रेतेन्द्रेण स्वरामि
यत्र योगेश्वर कृष्ण चरवार्धोधरतरः तत्र श्रीजयार्भूते द्वारे धर्मधर्मा स्मृते सकलकल्याण भाजनोत्तराय देव स्वयमुद्यं प्रजां शरणं हरिं सर्वदा कार्येषु मङ्गलम् येषां प्रतिष्ठो भगवान् मङ्गलाय तदाने हेलारस्तेषां देस्तेषां कृतस्तेषां अन्तराभवः येषां देवरस्याम हृदयस्थो हृदयात्मना